ॐ नमस्ते रुद्रमन्यवपुतो तदिकमे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनुरघोरा पापकाशिनी दयानस्तन्वा संतमया गिरिसन्ता विचाकसी जामि कुङ्गिरिसन्तहस्ते विभर्षस्तवे शिवाङ्गिरिकृतां गुरुमाहि पुंसी गुरुकं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि जदानः सर्वमिज्जगद यक्ष्मागुं सुमना असत अभ्यवोचरधिवक्ता प्रथमो दैव्यो विखक अहिश सर्वाञ्जं भयन् सर्वाश्च जातु धान्यो धराचीः पराशुः असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जेचैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैका गुंहेण ईमहे असौजो वसर्पति नीलग्रीवो विलोहितः भूतैनं गोपा अदृशन्नदृशन् नुदहाडः सदृष्टो मृडया दिनः नमस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अतो जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम्ब जास्यते हस्तैकवः पराता भगवो वप विजयन्धनुः कपर्दिन्यो विशल्यो माणवा उत अनेशन्नस्य जा इकवः आभूरस्य निकम् गदिः जाते हेतिर्मीनुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्माया परिभुज परिते धन्वनो हेतिरस्मान् विरक्तु विश्वतः अतो जाति कृदिस्तवारे अस्मन्निदेहितं अवतर्यधनुष्ट्रागुं सहस्राक्षसते भूरे निशीर्जशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तवधन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा
मानोपधीः पितरं मोदमातरं मानः प्रियासन्वो रुद्ररीरिकः मानस्तो केतनये मान आयुखि मानो गोकुमानो अश्वे गुरीरिकः मानो वीरान्रुद्रभाविनो वदीर्हविकमन्तः सदमित्वाः वामहे नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्तिन्दराय त्विखीमते पथीनां पतये नमो नमो हरिकेशायो भवीतिने पुष्टानां पतये नमो धन्वारिभ्यश्च वो नमो नमः आतन्व
कर्मानेभ्यः प्रतिदानेभ्यश्चो नमो नमः आयच्छद्भ्यो सद्भ्यश्चो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्चो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्चो नमो नमः सायानेभ्यः आसीनेभ्यश्चो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्चो नमो नमः सभाभ्यः सभापतिभ्यश्चो नमो नमो स्वेभ्यो स्वपतिभ्यश्चो नमो नमः आभ्यादिनीभ्यो विविध्यन्तिभ्यश्चो नमो नमः उडाभ्यस्तिभ्यश्चो नमो नमो गणेभ्यो गणपतिभ्यश्चो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्चो नमो नमो भृत्सेभ्यो भृत्सपतिभ्यश्चो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चो नमो नमः सेनाभ्यः सेनानिभ्यश्चो नमो नमो रथिभ्यो अरथेभ्यश्चो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्चो नमो नमो महद्भ्यो अर्भकेभ्यश्चो नमः नमस्तक्षभ्यो रथकारेभ्यश्चो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चो नमो नमो निकादेभ्यः कुञ्जिष्ठेभ्यश्चो नमो नमः स्वाधिभ्यो मृगायुधश्चो नमो नमः स्वभ्यः स्वपादिभ्यश्चो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपताये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कवर्दिने च गुप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशायाय च शिपिविष्टाय च नमो मीदृष्टमाय चेभुमते च नमो विश्वाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्धाय च समृद्धे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिनाय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वसवन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्जाय च खल्याय च नमो
वन्याय च पक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आसुखेणाय च सुरताय च नमः सूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूदिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेकुधिमते च नमस्तीक्ष्णे काले चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः कात्याय च नीव्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैषन्ताय च नमः कूप्याय च भट्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च विद्याय च नमो वर्ष्याय च वर्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुरुल्याय च नमः सव्याय च फेन्याय च नमः शिखल्याय च प्रवाहजाय च नमः शिगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्ताये च नमः हिरण्याय च प्रपर्याय च नमो वृज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेहजाय च नमो धृतज्याय च निवेद्याय च नमः काट्याय च गौरेशाय च नमः सुखियाय च हरिद्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलव्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुराणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृभ्यो धनुकृतश्च वो नमो नमो वः कीरिकेभ्यो देव
देवानागुहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनिहतेभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहित आसां प्रजानां मेघां पशूनां वा भीर्मारोमोचनः किञ्चन ममत इमा रुद्राय तव से कपर्दिने क्षय द्वीराय प्रभरा महे मतिः जता सम सद्विपदे चतुःपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्र शिवा तनुः शिवा विश्वाहा भेखजी शिवा रुद्रश भेखजी तयानो मृडजीवसे परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेकस्य दुर्मतिरगायोः अवस्थिरा मघवध्यस्तानुवामी त्वस्तोपायतनयाय मृड मीदुष्टमशिव तमशिवो नः सुमना भव परमे वृक्ष आयुधन् निधाय कृतिं वसान आचर पिनाकं निभ्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः चास्ते सहस्रगुं हेतयो न्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रसो बाहवोस्तव हेतयः तासामी सानो भगवः पराचीना मुखाकृति असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम् एका पुंसहस्रयो जने वदन्वानि तन्मसि अस्मिन् महत्यर्णवे अरिक्षे भवा अधि एका पुंसहस्रयो जने वदन्वानि तन्मसि नीलग्रीवाः सितिकण्ठादिवगुं रुद्रा उपसृताः एकागुंसहस्रयो जने वदन्वानि तन्मसि नीलग्रीवाः सितिकण्ठाः सर्वा अधः क्षमाचराः एकागुंसहस्रयो जने वदन्वानि तन्मसि जे वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः एकागुंसहस्रयो जने वदन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः तेकागुंसहस्रयो जने वदन्वानि तन्मसि जे पथां पथि रक्षय ऐरवृदा आयुर्युधः तेकागुंसहस्रयो जने वदन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रीकाहस्तानि गङ्गिणः एकागुंसहस्रयो जने वदन्वानि तन्मसि जेन्ने भुवि विद्यन्ति पात्रे भुविवतो जनान्न एकागुंसहस्रयो जने वदन्वानि तन्मसि जयेतावन्त
तस्य भूया पुंसश्च दिशो रुद्रादितस्थिरे देखा पुंसहस्रयो जने वधन्वानि तन्मासि नमोऽस्तु रुद्रेभ्यो जे दिविजेकां वर्घमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशोर्द्वाः तेभ्यो नमो अस्तु ते नो बन्तु ते नो मृळयन्तु ते जन्तुमोजशनो द्वेष्टितमेकाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो ज्येष्ठरिक्षे जेखां वातिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृळयन्तु ते जन्तुमोजश्च नो द्वेष्टितमेकाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृळयन्तु ते जन्तुमोजश्च नो द्वेष्टितमेकाञ्जं मे दद्मः हरिः ॐ मा